ज्ञानम् यत्र ज्ञानम् मतम् मम तच्छेत्रम् यच्च यात्रिक्च यद्विकारे यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधै पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितै महाभूतान्यहङ्कारो बुद्धिरव्युक्तमेव च इन्द्रियाणि दशैकम् च पञ्चचेन्द्रियगोचराः इच्छा द्वेष सुखम् दुःखम् सङ्घातश्चेतना धृतिः एतच्छेत्रम् समासेन स्वविकारमुदाहृतम् अमानित्वमदम् विद्वम् अहिंसाम् शान्तिरार्जवम् आचार्योपासनम् शौचम् स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् मनहङ्कार एव च जन्म मृत्युजराव्याधे दुःख दोषानुदर्शनम् असक्तिरद्रभ्यस्वङ्ग पुत्रदार गृहादिशो नित्यम् च समचित्तत्व मिष्टानिष्टोपपत्तिषु मयि चानन्य योगेन भक्तिरव्यविचारिणि विविक्तदेश सेवित्वम् मृतेर्जन संसति अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानम् निरतोऽन्यथा ज्ञेयम् यत्तत्र वक्ष्यामि यज्ञात्वा मृतमश्नुते अनादिवत् परम् ब्रह्म न सत्तन्नासदुच्यते सर्वदा पाणिपादम् तत् सर्वतोक्ष्यशिरोमुखम् सर्वदा श्रुतिमल्लोके सर्वमावृत्यतिष्ठते सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् असक्तम् सर्वदृच्चैव निर्गुणम् गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरम् चरमेव च सूक्ष्मत्वात् तत् विज्ञेयम् दूरस्थम् चान्तके च तत् आविभक्तम् च भूतेषु विभक्तमिव च स्थितम् भूतवर्तृच्च तज्ज्ञेयम् ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानम् ज्ञेयम् ज्ञानगम्यम् हृदि सर्वस्य विष्ठितम् इति क्षेत्रम् तथा ज्ञानम् ज्ञेयम् चोक्तम् समासतः मदभर्ता एतद् विज्ञाय मदभावायोपपद्यते प्रकृतिम् पुरुषम् चैव विद्यनादि उभावपि विकारश्च गुणाश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानाम् भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणम् गुणसङ्गोऽस्य सदा सत्यो निजन्मसु उपद्रष्टानुबन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवम् वेत्ति पुरुषम् प्रकृतिम् च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयो विजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्त श्रुत्वा निद्या उपासते तेऽपि चापि तरन्येव नृत्यम् श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वम् स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धे परदर्शः समम् सर्वेषु भूतेषु तिष्ठन्तम् परमेश्वरम् विनव्यत्वविनश्यन्तम् य पश्यति स पश्यति समम् पश्यन् हि सर्वत्र समवस्थितमेश्वरम् न हिन्यस्तात्मनात्मानम् ततो याति पराम् गतिम् प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारम् स पश्यति यदा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारम् ब्रह्म सम्पद्यते तथा अनादित्वा निर्गुणत्वात् परमात्माव्यमव्यय शरीरस्थोऽपि कौन्तेय्य न करोति न लिप्यते
यदा सर्वगतं सौम्यात् दाकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्रे तथा कृत्स्नं प्रकाशयति भारत क्षेत्र क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा रोदः प्रकृते मोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्र क्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः श्रीनारायणार्पणमस्तु हरिः ॐ। अथ गुणत्रय विभाग योग नामको चतुर्दशो अध्यायः प्रारभ्यते। श्रीभगवानुवाच परं भोय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्वेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहम् सम्भव सर्वभूतानां ततो भवति भारत सर्वयोनिष कौन्तेय्य मूर्तय सम्भवन्ति याः तासां ब्रह्म महद्योनिं रहं बीजप्रदः पिता सत्त्वं रजस्तम इति गुणा प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहि देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकामनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन च नख रजो रागात्मकं विद्धि कृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय्यात् कर्मसङ्गेन देहिनम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनाम् प्रमादालस्य निद्राभि तन्निबध्नाति भाजता सत्त्वं सुखे सञ्जयति रजकर्मणि भारत ज्ञानमावृत्य कुतमा प्रमादे सञ्जयत्यता रजस्तमश्चापि भूय सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृथं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भ कर्मणां शमः स्पृहा राजस्येतानि जायन्ते विवृद्धे भरतर्षभा अप्रकाशोपवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे गुरुनन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहवृत् तदोत्तमविदां लोकान् नवलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गि सुजायते तथा प्रलेन तस्तमसि मूढयोनि सुजायते कर्मणः सुकृतस्याहो सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वा सञ्जायते ज्ञानम् रजसो लोभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारम् यदा दृष्टा न पश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽपि गच्छति गुणानेतान्नतिन्देहिते समुद्भवान् जन्म मृत्युचरा दुःखैर्विमुक्ते मृतमश्नुते अर्जुन उवाच केरलिङ्गेऽस्मिन् गुणान्नेतान् नतितो भवति प्रभो
किमाचार कथम चेता त्रिगुणा नति वर्तते श्री भगवान वाच प्रकाशम च प्रवृत्तिम च मोहमेव च पांडव न त्वेष्टि संप्रवृत्तानि न निवृत्तानि कांक्षते उदासेन वदासेनो गुणैर्यो न विचल्यते गुणा वर्तन्त इत्येव यो वतिष्ठति विङ्गते समदुःख सुख स्वस्थ समलोष्टास्म कांचन तुल्य प्रिया प्रियो धीर तुल्य निन्दात्म संस्तुतिः मानापमानयोस्तुल्य तुल्यो मित्रारिपक्षयो सर्वारम्भ परित्यागी गुणातीतस्य उच्यते मां च योग्य विचारेण भक्ति योगेन सेवते सगुणान् समतीत्येतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याप्ययस्य च शाश्वतस्य च धर्मस्य सुखस्येकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशो अध्यायः श्रीनारायणार्पणमस्तु हरि ओम। अथ पुरुषोत्तम योग नामक पंचदशो अध्यायः प्रारभ्यते। श्री भगवान उवाच उर्वमूलात्मकः शाखम् अश्वत्थम् काहुरप्ययम् छन्दान्ते यस्य वर्णानि यस्तम् वेद स वेद वेत् अधश्चोर्वम् प्रसृतास्तस्य शाखा गुणा प्रवृत्ता विषय प्रबालाः अधश्च मूलान्यनुसन्तनानि कर्मानुबन्धेनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादर्न च सम्प्रतिष्ठा अश्वस्थमेनम् स्वविरोधमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदम् तत्परिमार्गितव्यम् यस्मिन् गतानि निवर्तन्ते भूयः तमेव चाद्यम् पुरुषम् प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणे निर्मानमोहाचितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैर्गच्छन्त्यमूढा पदमव्ययम् तत् न तलभासयते सोऽर्घ्यो न शशाङ्को न पापकः यद्गत्वा न निवर्तन्ते तद्भाव परमम् मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानिन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरम् यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहेत्वेतानि संयाते वायुर्गन्धानि वाशयात् श्रोत्रम् चक्षुस्पर्शनम् च रसनम् घ्राणमेव च अदेष्टायम् मनश्चायम् विषयानुपसेपते उत्क्रामन्तम् स्थितम् वापि भुञ्जानम् वा गुणान्वितम् विमूढानानुपश्यन्ते पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनम् पश्यन्त्यात्मन्यवस्थितम् यतन्तोऽप्यकृतात्मानो नैनम् पश्यन्त्यचेतसः यदादित्यगतम् तेजो जगद्भासयते खिलम् यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्धिमामकम् गामाभिश्च च भूतानि धारयाम्यहमोचसा कृष्णामि चौषधे सर्वा सोमो भूत्वा रसात्मकः अहम् वैश्वानरो भूत्वा प्राणिनाम् देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नम् चतुर्विधम् सर्वस्य चाहम् मृदसन्निविष्टो मद्दस्मृतिर्ज्ञानमपोहनम् च वेदेभ्य सर्वैरहमेव विद्यो वेदान्तकृत्वेदविदेव चाहम् त्वामिव पुरुषो लोके चरश्चक्षर एव च चरः सर्वाणि भूतानि
कोटस्तोक्षर उच्यते उत्तमा पुरुषस्त्वन्यः परमात्मेभ्युदारितः यो लोकत्रयमामिष्य विवर्त्य व्यय ईश्वरः यस्माच्छर्मतेतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे कथिता पुरुषोत्तमा यो मामेव सम्बोधो जानाति पुरुषोत्तमम् स सर्वविद् भजते माम् सर्वथा वेद्य भाजत इति गुह्यतमम् शास्त्रम् इदमुक्तम् मया नः एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यस्य भाजत ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः श्रीनारायणार्पणमस्तु हरिः ॐ। दैवासुरसंपद विभाग योग नामको षोडशोऽध्यायः आरभ्यते श्रीभगवानुवाच अवयम् सत्त्वसंशुद्धे ज्ञानम् योगव्यवर्धितिः दानम् तमश्च यज्ञश्च स्वाध्यायस्तप आजपम् अहिंसा सत्यमक्रोध त्यागः शान्तिरपेशुनम् दया भूतिस्वलोलुप्त्वम् मार्दवम् भैरचाफलम् तेजक्षमादृते शौचम् अद्रोहो नापि मान्यता भवन्ति सम्पदम् देवीम् अविजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारस्यमेव च अज्ञानम् चाविजातस्य पार्थसम्पदमासुरीम् देवी सम्पद्विमोक्षाय निबन्धाय सुरीमता मासु च सम्पदम् देवीम् अभिजातोऽसि पाण्डव द्वाभूत सर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरश प्रोक्ता आसुरम् पाठ मे शृणो प्रवृतिम् च निवृत्तिम् च जनानापि दुरासुराः न शौचम् नापि चाचारो न सत्यम् तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनिश्वरम् अपरस्पर सम्भूतम् किमन्यत्कामहेतुकम् एताम् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माण छयाय जगतो हिता काममाश्रित्य दुष्पूरम् दम्भमानवदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते सचिव्रताः चिन्तामपरिमेयाम् च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावदति निश्चिताः आशापाशसतैर्बद्धा कामक्रोधपरायणाः एहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमस्य मया लब्धम् इमम् प्राप्स्यसि मनोरथम् इदमस्तेदमपि मे भविष्यति पुनर्धनम् असौ मया हता शत्रो हनिस्ते चापरानपि ईश्वरोऽहमहम् भोगे सिद्धोऽहम् बलवान् सुखी आढ्यो वेद्यनवानस्मि कोऽन्योऽस्ते सदृशो मया यच्छेतास्यामि मोदिस्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमादृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितास्तब्धा धनमानपदान्विताः यजन्ते नाम यज्ञेस्ते स्तम्भेन्नाविधिपूर्वकम् अहङ्कारम् बलम् दर्पम् कामम् क्रोधम् च संश्रिताः मात्मात्मपरदेहेषु प्रदिशन्तोऽप्यसूयकाः तानहम् दिशतः क्रूरान् संसारे सुन्दराधमान् क्षिपाम्यजस्त्रमशुभान् नासुरी श्रीव योनिषु आसुरीम् योनिमापन्ना मूढा जन्मनि जन्मने मामप्राप्येव कौन्तेय ततो यान्त्यतमाम् गतिम् त्रिविधम् नरकस्येतम् द्वारम् नाशनमात्मनः कामः क्रोधस्तथा लोभः
तस्मात्त्रयम् व्यजेत एतैर्विमुक्तः कौन्तेयः समुद्वारस्त्रिभिर्नरः आचार्यस्यात्मनः श्रेयः ततो याति पराम् गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते।